श्रीविष्णु अष्टोत्तरशतनाम स्तोत्रम् अष्टोत्तरशतं नाम्ना विष्णुरतुलतेजसः यस्य श्रवणमात्रेण नरो नारायणो भवेत्। विष्णुर्जिष्णुर्वकडकारो देवदेवो वृषाकपिः दामोदरो दीनबन्धो रादिदेवो अदिते स्तुतः पुण्डरीकः परमानन्दः परमात्मा परात्परः परशुधाविविश्वात्मा कृष्णः कलिमलापः कौस्तुभोद्भाषितो रसको नरो नारायणो हरिः हरो हरिप्रियः स्वामी वैकुण्ठो विश्वतोमुखः ऋषिकेशो अपमेयात्मा वाराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः रामो विरामो विरजो रावणाविरमापति वैकुण्ठवासी वसुमान् धनदो धरणीधरः धर्मेशो धर्मीनाथो ध्येयो धर्मभृताम्बरः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सर्वगः सर्ववित् सर्वः शरण्यः साधुवल्लभः कौसल्यानन्दनः श्रीमान् राक्षसः कुलनाशकः जगद्कर्ता जगद्धर्ता जगज्जेता जनार्तिः जानकीवल्लभो देवो जयरूपो जलेश्वरः क्षीराब्धिवासी क्षीराब्धि तनया वल्लभस्तथा शेषशायी पन्नगारी वाहनो विष्टरश्रवः माधवो मधुरानाथो मुकुन्दो मोहनासनः दैत्यादिः पुण्डरीकाक्षो यच्युतो मधुसूदनः सोमसूर्याग्निनयनो नृसिंहो भक्तवत्सलः नित्यो निरामयसनशुद्धो वरदेवो जगतप्रभुः यग्रीवो जितविपु रूपेन्द्रो वृकमणिपतिः सर्वदेवमयः श्रीशः सर्वाधारः सनातनः सौम्यः सौम्यपदः स्रष्टा विकसेनो जनार्दनः यशोदातनयो योगी योगशास्त्रपारायणः रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः इति ते कथितं दिव्यां नाम्नाष्टोत्तरं शतम् सर्वपापहरं पुण्यां
दिव्यो व्यतुलतेजसः दुःखदाविद्वदुर्भाग्यो नाशनं सुखवर्धनां सर्वसम्पत्करं सौम्यां महापातकनाशनां प्रातरुत्थाय विप्रेन्द्र पठेदेकाग्रमानसः तस्य नश्यन्ति विपदां राशयः सिद्धिमाप्नुयात् इति श्रीविष्णोः अष्टोत्तरशतनाम स्तोत्रम्। श्रीविष्णु अष्टोत्तरशतनाम स्तोत्रम्। अष्टोत्तरशतं नाम्ना विष्णुरतुलतेजसः यस्य श्रवणमात्रेण नरो नारायणो भवेत्। विष्णुर्जिष्णुर्वकटकारो देवदेवो वृषाकपिः दामोदरो दीनबन्धु आदिदेवो अदितेस्तुतः पुण्डरीकः परमानन्दः परमात्मा परात्परः परशुधाविविश्वात्मा कृष्णः कलिमलापः कौस्तुभोद्भाषितो रसको नरो नारायणो हरिः हरो हरिप्रियः स्वामी वैकुण्ठो विश्वतोमुखः ऋषिकेशो अपमेयात्मा वाराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः रामो विरामो विरजो रावणारिरमापति वैकुण्ठवासी वसुमान् धनदो धरणीधरः धर्मेशो धर्मीनाथो ध्येयो धर्मभृताम्बरः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सर्वगः सर्ववित् सर्वः शरण्यः साधुवल्लभः कौसल्यानन्दनः श्रीमान् राक्षसः कुलनाशकः जगद्कर्ता जगद्धर्ता जगज्जेता जनार्तिः जानकीवल्लभो देवो जयरूपो जलेश्वरः क्षीराब्धिवासी क्षीराब्धि तनया वल्लभस्तथा शेषशायी पन्नगारी वाहनो विष्टरश्रवः माधवो मधुरानाथो मुकुन्दो मोहनासनः दैत्यादिः पुण्डरीकाक्षो यच्युतो मधुसूदनः सोमसूर्याग्निनयनो नृसिंहो भक्तवत्सलः नित्यो निरामयसनशुद्धो वरदेवो जगतप्रभुः यग्रीवो जितविपु रूपेन्द्रो वृकमणिपतिः सर्वदेवमयः श्रीशः
सर्वाधारः सनातनः सौम्यः सौम्यपदः स्रष्टा विकसेनो जनार्दनः यशोदातनयो योगी योगशास्त्रपारायणः रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः इति ते कथितं दिव्यां नाम्नाष्टोत्तरं शतम् सर्वपापहरं पुण्यां दिव्यो रतुलतेजसः दुःखदारिद्र्यदौर्भाग्य नाशनं सुखवर्धनम् सर्वसम्पत्करं सौम्यां महापातकनाशनां प्रातरुत्थाय विप्रेन्द्र पठेदेकाग्रमानसः तस्य नश्यन्ति विपदां राशयः सिद्धिमाप्नुयात् इति श्रीविष्णोः अष्टोत्तरशतनामस्तोत्रम् श्रीविष्णु अष्टोत्तरशतनामस्तोत्रम् अष्टोत्तरशतं नाम्ना विष्णोरतुलतेजसः यस्य श्रवणमात्रेण नरो नारायणो भवेत् विष्णुर्जिष्णुर्वकटकारो देवदेवो वृषाकपिः दामोदरो दीनबन्धु रादिदेवो अदिते स्तुतः पुण्डरीकः परमानन्दः परमात्मा परात्परः परशुधाविविश्वात्मा कृष्णः कलिमलापः कौस्तुभोद्भाषितो रसको नरो नारायणो हरिः हरो हरिप्रियः स्वामी वैकुण्ठो विश्वतोमुखः ऋषिकेशो अपमेयात्मा वाराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः रामो विरामो विरजो रावणारिरमापति वैकुण्ठवासी वसुमान् धनदो धरणीधरः धर्मेशो धर्मीनाथो ध्येयो धर्मभृताम्बरः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सर्वगः सर्ववित् सर्वः शरण्यः साधुवल्लभः कौसल्यानन्दनः श्रीमान् राक्षसः कुलनाशकः जगद्कर्ता जगद्धर्ता जगज्जेता जनार्तिः जानकीवल्लभो देवो जयरूपो जलेश्वरः क्षीराब्धिवासी क्षीराब्धि तनया वल्लभस्तथा शेषशायी पन्नगारी वाहनो विष्टरस्रवः माधवो मधुरानाथो
मुकुन्दो मोहनासनः दैत्यादिः पुण्डरीकाक्षो यच्युतो मधुसूदनः सोमशो व्याग्निनयनो नृसिंहो भक्तवत्सलः नित्यो निरामयसनशुद्धो वरदेवो जगतप्रभुः यग्रीवो जितविपु रूपेन्द्रो वृकमणिपतिः सर्वदेवमयः श्रीशः सर्वाधारः सनातनः सौम्यः सौम्यपदः स्रष्टा विकसेनो जनार्दनः यशोदातनयो योगी योगशास्त्रपारायणः रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः इति ते कथितं दिव्यां नाम्नाष्टोत्तरं शतम् सर्वपापहरं पुण्यां दिव्यो रतुलतेजसः दुःखदारिद्र्यदौर्भाग्य नाशनं सुखवर्धनां सर्वसम्पत्करं सौम्यां महापातकनाशनां प्रातरुत्थाय विप्रेन्द्र पठेदेकाग्रमानसः तस्य नश्यन्ति विपदां राशयः सिद्धिमाप्नुयात् इति श्रीविष्णोः अष्टोत्तरशतनामस्तोत्रम् श्रीविष्णु अष्टोत्तरशतनामस्तोत्रम् अष्टोत्तरशतं नाम्ना विष्णोरतुलतेजसः यस्य श्रवणमात्रेण नरो नारायणो भवेत् विष्णुर्जिष्णुर्वकटकारो देवदेवो वृषाकपिः दामोदरो दीनबन्धु रादिदेवो अदिते स्तुतः पुण्डरीकः परमानन्दः परमात्मा परात्परः परसुधाविश्वात्मा कृष्णः कलिमलापः कौस्तुभोद्भाषितो रसको नरो नारायणो हरिः हरो हरिप्रियः स्वामी वैकुण्ठो विश्वतोमुखः ऋषिकेशो अपमेयात्मा वाराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः रामो विरामो विरजो रावणारिरमापति वैकुण्ठवासी वसुमान् धनदो धरणीधरः धर्मेशो धर्मीनाथो ध्येयो धर्मभृताम्बरः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सर्वगः सर्ववित् सर्वः शरण्यः साधुवल्लभः कौसल्यानन्दनः श्रीमान्
राक्षसः कुलनाशकः जगद्कर्ता जगद्धर्ता जगज्जेता जनार्तिः जानकी वल्लभो देवो जयरूपो जलेश्वरः क्षीराब्धिवासी क्षीराब्धि तनया वल्लभस्तथा शेषशायी पन्नगावी वाहनो विष्टरस्वः माधवो मधुरानाथो मुकुन्दो मोहनासनः दैत्यादिः पुण्डरीकाक्षो यच्युतो मधुसूदनः सोमसूर्याग्निनयनो नृसिंहो भक्तवत्सलः नित्यो निरामयसनशुद्धो वरदेवो जगतप्रभुः यग्रीवो जितविपु रूपेन्द्रो वृकमणिपतिः सर्वदेवमयः श्रीशः सर्वाधारः सनातनः सौम्यः सौम्यपदः स्रष्टा विकसेनो जनार्दनः यशोदातनयो योगी योगशास्त्रपारायणः रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः इति ते कथितं दिव्यां नाम्नाष्टोत्तरं शतम् सर्वपापहरं पुण्यां दिव्यो रतुलतेजसः दुःखदारिद्र्यदौर्भाग्य नाशनं सुखवर्धनां सर्वसम्पत्करं सौम्यां महापातकनाशनां प्रातरुत्थाय विप्रेन्द्र पठेदेकाग्रमानसः तस्य नश्यन्ति विपदां राशयः सिद्धिमाप्नुयात् इति श्रीविष्णोः अष्टोत्तरशतनामस्तोत्रम् श्रीविष्णु अष्टोत्तरशतनामस्तोत्रम् अष्टोत्तरशतं नाम्ना विष्णोरतुलतेजसः यस्य श्रवणमात्रेण नरो नारायणो भवेत् विष्णुर्जिष्णुर्वकटकारो देवदेवो वृषाकपिः दामोदरो दीनबन्धु रादिदेवो अदितेस्तुतः पुण्डरीकः परमानन्दः परमात्मा परात्परः परशुधाविविश्वात्मा कृष्णः कलिमलापः कौस्तुभोद्भाषितो रसको नरो नारायणो हरिः हरो हरिप्रियः स्वामी वैकुण्ठो विश्वतोमुखः ऋषिकेशो अपमेयात्मा वाराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः रामो विरामो विरजो
रावणाविरमापति वैकुण्ठवासी वसुमान् धनदो धर्मीधरः धर्मेशो धर्मीनाथो ध्येयो धर्मभृताम्बरः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सर्वगः सर्ववित् सर्वः शरण्यः साधुवल्लभः कौसल्यानन्दनः श्रीमान् राक्षसः कुलनाशकः जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिः जानकीवल्लभो देवो जयरूपो जलेश्वरः क्षीराब्धिवासी क्षीराब्धि तनया वल्लभस्तथा शेषशायी पन्नगारी वाहनो विष्टरश्रवः माधवो मधुरानाथो मुकुन्दो मोहनासनः दैत्यादिः पुण्डरीकाक्षो यच्युतो मधुसूदनः सोमसूर्याग्निनयनो नृसिंहो भक्तवत्सलः नित्यो निरामयसनशुद्धो वरदेवो जगतप्रभुः यग्रीवो जितविपु रूपेन्द्रो वृकमणिपतिः सर्वदेवमयः श्रीशः सर्वाधारः सनातनः सौम्यः सौम्यपदः स्रष्टा विकसेनो जनार्दनः यशोदातनयो योगी योगशास्त्रपारायणः रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः इति ते कथितं दिव्यां नाम्नाष्टोत्तरं शतम् सर्वपापहरं पुण्यां दिव्यो रतुलतेजसः दुःखदारिद्र्यदौर्भाग्य नाशनं सुखवर्धनां सर्वसम्पत्करं सौम्यां महापातकनाशनां प्रातरुत्थाय विप्रेन्द्र पठेदेकाग्रमानसः तस्य नश्यन्ति विपदां राशयः सिद्धिमाप्नुयात् इति श्रीविष्णोः अष्टोत्तरशतनामस्तोत्रम् श्रीविष्णु अष्टोत्तरशतनामस्तोत्रम् अष्टोत्तरशतं नाम्ना विष्णोरतुलतेजसः यस्य श्रवणमात्रेण नरो नारायणो भवेत् विष्णुर्जिष्णुर्वकटकारो देवदेवो वृषाकपिः दामोदरो दीनबन्धु रादिदेवो अदिते स्तुतः पुण्डरीकः परमानन्दः परमात्मा परात्परः परशुधाविविश्वात्मा
कृष्णः कलिमलापः कौस्तुभोद्भाषितो रसको नरो नारायणो हरिः हरो हरिप्रियः स्वामी वैकुण्ठो विश्वतोमुखः ऋषिकेशो अपमेयात्मा वाराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः रामो विरामो विरजो रावणारिरमापति वैकुण्ठवासी वसुमान् धनदो धरणीधरः धर्मेशो धर्मीनाथो ध्येयो धर्मभृताम्बरः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सर्वगः सर्ववित् सर्वः शरण्यः साधुवल्लभः कौसल्यानन्दनः श्रीमान् राक्षसः कुलनाशकः जगद्कर्ता जगद्धर्ता जगज्जेता जनार्तिः जानकीवल्लभो देवो जयरूपो जलेश्वरः क्षीराब्धिवासी क्षीराब्धि तनया वल्लभस्तथा शेषशायी पन्नगारी वाहनो विष्टरश्रवः माधवो मधुरानाथो मुकुन्दो मोहनासनः दैत्यादिः पुण्डरीकाक्षो यच्युतो मधुसूदनः सोमसूर्याग्निनयनो नृसिंहो भक्तवत्सलः नित्यो निरामयसनशुद्धो वरदेवो जगतप्रभुः यग्रीवो जितविपुः रूपेन्द्रो रुकमणिपतिः सर्वदेवमयः श्रीशः सर्वाधारः सनातनः सौम्यः सौम्यपदः स्रष्टा विकसेनो जनार्दनः यशोदातनयो योगी योगशास्त्रपारायणः रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः इति ते कथितं दिव्यां नाम्नाष्टोत्तरं शतम् सर्वपापहरं पुण्यां दिव्यो रतुलतेजसः दुःखदारिद्र्यदौर्भाग्य नाशनं सुखवर्धनां सर्वसम्पत्करं सौम्यां महापातकनाशनां प्रातरुत्थाय विप्रेन्द्र पठेदेकाग्रमानसः तस्य नश्यन्ति विपदां राशयः सिद्धिमाप्नुयात् इति श्रीविष्णोः अष्टोत्तरशतनामस्तोत्रम्।